अस्तु मन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि वरासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे चतुश्चत्वारिंशः पाठः गतपाठः प्रवृत्तः। तत्र आम् वयं विहाय सो विह इति वक्तव्यम् इति वार्तिकं पठितवन्तः। नाम खचि परतः विहाय स शब्दस्य स्थाने विह इति आदेशः भवति। किञ्च सः खच् विकल्पेन डित् अपि भवति। अतः विहङ्गः विहङ्गमः भुजङ्गः भुजङ्गमः इति इमानि रूपाणि अत्र भवन्ति इति एतावदेव अस्माभिः गते पाठे पठितमासीत्। ततः अन्यविधं शङ्कासमाधानं सर्वं गते पाठे प्रवृत्तम् आसीत्। एषः चतुश्चत्वारिंशः पाठः आसीत्। अधुना तावत् पञ्चचत्वारिंशस्य पाठस्य आरम्भः अस्माकं क्रमे अग्रे भवति। तत्र इदानीम् अग्रिमं सूत्रं पठामः। सूत्रमस्ति द्विषत्परयोस्तापेः इति। एकक्षणं। द्विषत्परयोस्तापेः तृतीयाध्यायस्थं खच् प्रत्ययविधायकमेव एतदपि सूत्रं भवति। द्विषत्परयोः इति सप्तम्यन्तं पदं भवति। तापेः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति तापि इति शब्दस्य। कर्मण्यण् इत्यतः कर्मणि इत्यनुवर्तते। सुपिस्थः इत्यतः सुपि प्रियवशे वदः खच् इत्यतः खच्। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बद्धाः भवन्ति। ततः आम् सूत्रस्य अर्थः अस्माभिः कर्तव्यः। मूले तु तत्र स्पष्टत्वान्नोक्तः। नाम द्विषत् इति सुबन्तम् उपपदं कर्मरूपं च अथवा कर्मभूतं च अपि च परा एकम् एकम् उपपदं द्विषत् अपरम् उपपदं परा। एतदुषत् परयोः इति सप्तमी अस्ति खलु। अतः तत्रोपपदं सप्तमी स्थम् इत्यनेन सप्तमी सप्तम्यन्तमिदं बोध्यम्। तापेः नाम नाम द्विषत् इति कर्मण्युपपदे पर इति कर्मण्युपपदे ण्यन्तः यः तप धातुः तत्र नाम एकं तु रूपं भवति तपति तपसन्तापे इति धातुः खलु। तर्हि ततः णिच् प्रत्ययं यदि कुर्मः प्रेरणार्थकं तर्हि धातुः जायते तापि। उपधः वृद्धिः भवति अतो उपधायाः इत्यनेन तापयति तापयतः तापयन्ति इति इमानि रूपाणि भवन्ति। यथा पठति इत्येतस्य पाठयति पाठयतः इत्यादीनि रूपाणि भवन्ति तथा। हम्म।
अतः तापेः खच् इति प्रत्ययः भवति। नाम द्विषत् अथवा पर इति उपपदे सति णिजन्तः यः तापधातु तस्मात् खच् इति प्रत्ययः भवति इति एतस्य तत्र सूत्रस्य अर्थः भवति। इदानीं खचमाश्रित्य ह्रस्वकार्यम् अग्रिमसूत्रेण अत्र उच्यमानं वर्तते। उदाहरणद्वयं साधनीयं वर्तते। द्विषन्तपः परन्तपः इति। तर्हि तत्र द्विषन्तं तापयति। द्विषत् इति तत्र शत्रन्तः प्रयोगः अस्ति। द्विषन्तं तापयति इति विग्रहे द्विष अप्रीतौ इति धातोः शत्रुप्रत्ययं कृत्वा द्विषत् इति शब्दः सिद्धः भवति, यस्य ग्रहणम् अत्र सूत्रे कृतम् अस्ति। द्वेषं कुर्वन्तं तापयति इति। तर्हि तत्र द्विषत् इति उपपदे कर्मण्युपपदे तापि नाम णिजन्तः यः तापि इति धातुः, तस्मात् द्विषत् परयोस्तापेः इत्यनेन खच् प्रत्ययः भवति। का स्थितिः जाता? द्विषत् अम् इत्यस्य सुब्लुक् इत्यादिकं तत्सर्वं पूर्ववदेव अवगन्तव्यम्। द्विषत् तापि खच्, खचः अवशिष्टः अ। हम्म। इदानीम् अत्र सूत्रमग्रे उच्यते खचि ह्रस्वः षाष्ठम् इदं सूत्रम् अर्थात् सप्तमाध्यायस्थम् इदं सूत्रम्। तत्रोच्यते आदौ पदच्छेदं पश्यामः। खचिति सप्तम्यन्तं भवति, ह्रस्वः इति प्रथमान्तं भवति। ततः तत्र उच्यते खच् परे णौ। अत्र अनुवृत्तिः द्रष्टव्या नाम णौ इति कुतः अनुवर्तते इति। हम्म? आ, दोषोणौ अत्र यदा वयं सूत्रक्रमं पश्यामः इतः पूर्वं दोषोणौ इत्यतः णौ इति अनुवर्तते। अत्र पश्यन्तु व्याख्याता अपि स्मारयति। ऊदुपधायाः गोहः इत्यतः उपधायाः इति च अनुवर्तते। समीचीनम्। अतः सूत्रार्थः लभ्यते खच्परेणौ नाम तादृशः णिच् यदा परतः भवति यस्मात् णिचः अपि परे खच् भवति तदा किं भवति? उपधायाः ह्रस्वः स्यात् इति। तर्हि अस्माकं पुरतः का स्थितिः अस्ति? तत्र आम् द्विषत् ताप इ खच्, खचः अवशिष्टः अस्ति। अतः ताप इत्यत्र अत उपधायाः इत्यनेन यः उपधादीर्घः जातः नाम अकारस्य स्थाने आकारः जातः तस्य ह्रस्वविधानं भवति। अतः तत्र द्विषत् तप् इ अर्थात् णिच् अ अर्थात् खच्। हम्म? तदनन्तरं णेर्णिटि इत्यनेन णेः लोपः भवति। द्विषत् तप् अ द्विषत् तपा एवं खलु। ततः उपपदसमासादिकम् इति भवति। तदनन्तरं सूत्रम् अस्माभिः पूर्वं पठितम् अस्ति, बहुवारं पठितम्। अरुर्द्विषदजन्तस्य मुम् तत्र द्विषत् शब्दः पठितः वर्तते। तेन मुम् आगमः भवति। स च मित्। अतः द्विषत् इत्यत्र यः अन्त्यः अच् तस्मात् परतः तस्य एव अवयवः सन् आगत्य सः मुम् तिष्ठति। अतः का स्थितिः जाता? द्विष न त
क्षन्तव्य द्विष मुम् हा द्विष मु त तप इदं मकारस्य नष्टापदान्त मुम् रूपः यः मकारः तस्य नष्टापदान्तस्य झल् इत्यनेन अनुस्वारः अनुस्वारस्य यै परसवर्णः इत्यनेन तस्य परसवर्णत्वेन नकारः अतः द्वि ष न त द्विषन्त तप इति स्थिते संयोगान्तस्य लोपः इत्यनेन तत्र नकारस्य लोपः क्षन्तव्य तकारस्य लोपः भवति अतः द्विषन्तपः इति एकं रूपं सिद्धं भवति द्विषन्तप विभक्तिकार्ये कृते द्विषन्तपः कः अस्य विग्रहः दृष्टः द्विषन्तं तापयति यः सः द्विषन्तपः नाम द्वेषं यः करोति तादृशं द्वेषं कुर्वन्तं जनं तापयति इति तत्र उच्यते स्पष्टम् एकम् उदाहरणं मान्यः आमाचार्य आम् धन्योऽस्मि इदानीं अन्यत् उपपदं नाम द्वितीयम् उपपदं यत् सूत्रे गृहीतं तत् पुरस्कृत्य पश्यामः परं तापयति धातुः तु एकः एव अस्ति परं तापयति इति परन्तपः इति तर्हि परः यः अस्ति तं तापयति समीचीनं तत्रापि सर्वापि प्रक्रिया पूर्वदेव अस्ति पर अं तप णिच् खच् खचि ह्रस्वः इत्यनेन ह्रस्वः सुब्लुक् पर तप् अ पर तप अरुर्दुषदजन्तस्य मम इत्यनेन ममागमे परन्तप इति रूपं सिद्धं भवति विभक्तिकार्ये कृते परन्तपः इति च रूपं सिद्धं भवति मान्यः आम् एतद् उदाहरणद्वयं यदि भवतां स्पष्टमस्ति तर्हि अधुना कश्चन विशिष्टः विचारः अत्र प्रवर्तते तदर्थं पूर्वपक्षः अवधानेन श्रोतव्यः किं तत्र उच्यमानमस्ति इति चेत् द्विषन्तं तापयति इति यथा तत्र द्विषन्तपः इति प्रयोगः साधितः तद्वत् स्त्रीलिङ्गे द्विषतीं तापयति इति विग्रहे द्विषतीं तपः इति प्रयोगः अपि स्यात् परन्तु स्त्रीलिङ्गे द्विषतीं तपः इति प्रयोगः नापेक्षितः द्विषती तापः इति एव प्रयोगः अपेक्षितः अस्ति इति तर्हि तत्र स्त्रीलिङ्गे अपि वस्तुतः द्विषती इति कर्मणि उपपदे स्त्रीलिङ्गे अपि द्विषति इति कर्मणि उपपदे तापि इति ण्यन्तात् धातोः खच् स्यात् उपधायाः खचि ह्रस्व इत्यनेन ह्रस्वः स्यात् अपि च द्विषत्परयोस्तापेः इत्यत्र द्विषत् शब्दः स्त्रीलिङ्गे न पठितः तत्र तु मूलप्रातिपदिकं पठितम् अतः तच्च प्रातिपदिकं पुल्लिङ्गशब्दस्य भवति स्त्रीलिङ्गे तु द्विषती इति प्रातिपदिकं भवति तर्हि तस्य ग्रहणं तु नाम स्त्रीलिङ्गे विद्यमानस्य ग्रहणं तु अत्र कर्तुं न शक्यते इति न वक्तव्यम् किमर्थम् यतः काचित् परिभाषा अस्ति किम् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति तत्र कुत्रापि शास्त्रे यदि प्रातिपदिकं मूलतः प्रातिपदिकं गृहीतं भवति
पुल्लिङ्गादिशब्दानां तर्हि तेन प्रातिपदिकेन लिङ्गसहितस्यापि नाम स्त्रीलिङ्गसहितस्यापि अथवा नपुंसकलिङ्गसहितस्यापि प्रातिपदिकस्य ग्रहणं भवति। सद्यः तत्र कौमुदी कक्षायामपि एतां परिभाषां भवन्तः नाम शब्दाधिकारप्रकरणेपि एतां परिभाषां भवत्सु केचन श्रुतवन्तः सन्ति अपि। अतः तस्याः परिभाषायाः कारणात् द्विषत्परयोस्तापेः इति सूत्रे द्विषत् इत्यनेन प्रातिपदिकेन स्त्रीलिङ्गे विद्यमानं द्विषति इति प्रातिपदिकमपि स्वीकर्तुं शक्यते। अतः द्विषति इति कर्मण्युपपदे सति तापेः खच् स्यात् ह्रस्वः स्यात्। अतः द्विषन्तपः इति यथा साधितं मुमागमादिकं कृत्वा द्विषतीं तपः इत्यपि रूपं स्यात् इति पूर्वपक्षः। तत्तु अनिष्टम् अस्ति। अतः अस्याः अनिष्टतायाः उपायः ग्रन्थकारेण उच्यमानः वर्तते। परन्तु यः पूर्वपक्षः अत्र मया उपस्थापितः सः किं भवतां स्पष्टः अस्ति वा अन्यः? आम् आचार्य आम्। सम्यक्। तर्हि अत्र शृण्वन्तु, पश्यन्तु। अत्रुच्यते यत् लिङ्गविशिष्टपरिभाषा अनित्या भवति। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति सर्वत्र प्रवर्तते एव इति नावश्यकम्। एवं खलु? एषा परिभाषा लक्ष्यानुरोधेन प्रवर्तते। यत्र लक्ष्यसिद्धिः जायमाना वर्तते तत्र प्रवृत्ता भविष्यति। कुरुः कुरु इत्यादीनां प्रातिपदिकसंज्ञार्थं इत्यादिभ्यः सुबुत्पत्त्यर्थं प्रातिपदिकसंज्ञार्थं च यत्र अपेक्षा नास्ति तत्र प्रवृत्ता न भविष्यति। किमर्थं? यतः एषा अनित्या अस्ति। अनित्यानि विधानानि एवमेव भवन्ति। नाम लक्ष्यं यदि सिद्ध्यति यदि तर्हि एव प्रवर्तन्ते, लक्ष्यं यदि न सिद्ध्यति तर्हि तु न प्रवर्तन्ते। लक्ष्यानुरोधेन एतेषां गतिः भवति। अतः किम् अस्ति? द्विषतीं तपः इति प्रयोगः नापेक्षितः। नाम द्विषत्परयोस्तापेः इति सूत्रे द्विषत् शब्देन तत्र तापेः खच् भवति, खचि ह्रस्व इत्यनेन ह्रस्वः भवति इत्यादिकं यथा उक्तं तथा स्त्रीलिङ्गे न भवति इति। कुतः? यतः द्विषत्परयोस्तापे इत्यत्र द्विषत् इत्यनेन स्त्रीलिङ्गे विद्यमानस्य द्विषति इति प्रातिपदिकस्य ग्रहणं न भवति। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्यस्याः परिभाषायाः अनित्यत्वात्। समीचीनम्। तर्हि तेन किं भवति? तेन इह न नाम स्त्रीलिङ्गे न भवति। अतः द्विषतीं तापयति इति विग्रहे द्विषति इति कर्मण्युपपदे तत्र तापयति नाम णिजन्तात् तापि इति धातोः तत्र कर्मण्यण इत्यनेन उत्सर्गः अण एव भवति। सम्यक्। का स्थितिः जायते? द्विषति तापि अ। समीचीनम्। ततः प्रकृते णेर्णिटि इत्यनेन णेः लोपः भवति। द्विषति ताप अ। द्विषति ताप। इदानीम् अत्र खच् एव नास्ति तर्हि मुमागमः न भवति। खच् तु वारितः लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात् इति। इदानीम् अग्रिमः प्रश्नः उत्तिष्ठति मनसि यत् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा अनित्या इति खलु उच्यते। तत्र मानं किम्? अर्थात् प्रमाणं किम्?
इति चेत् तत्प्रमाणं प्रायः पूर्वं चर्चितं वा अथवा प्रकरणान्तरे चर्चितं वा इति स्मरन्नस्मि, तथापि अत्र स्मारयामि। तत्र प्रमाणमस्ति घटघटीग्रहणम्। ह? घटघटीग्रहणात् नाम घटघटी इति ग्रहणकारणात् लिङ्गविशिष्टपरिभाषा नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति एषा परिभाषा अनित्या। तर्हि तदहं किञ्चित् बोधयामि भवतां कृते। अहं चिन्तयामि अस्माभिः हरतेरनुद्यमनेच् इति सूत्रं पठितमासीत् वा इति एकक्षणं दर्शयामि। हरतेरनुद्यमनेच् इत्यस्ति तत्र। हा, काशिकायाम् अस्तु, कुत्रापि द्रष्टुं शक्नुमः। अत्र एकं वार्तिकं पठ्यते, पश्यन्तु किम्। हा, पठितमेतत् पठितम् अस्माभिः। हरतेरनुद्यमनेच् इति सूत्रं पूर्वं पठितमस्ति। शक्तिलाङ्गलाङ्कुशतोमरयष्टि घटघटी धनुषु ग्रहेरुपसंख्यानं शक्तिग्रहः लाङ्गलग्रहः इत्यादीनि सूत्राणि तत्र, इत्यादीनि रूपाणि तत्र निर्मितानि। तर्हि तत्र अस्माकं मुख्यं विचारं कुर्मः। तत्र द्विषत्वरयोः स्थापे इत्यत्र किमुच्यमानं वर्तते खचिह्रस्वः इत्यत्र यत् घटघटीग्रहणात्। तर्हि तस्य कः अभिप्रायः नाम शक्तिलाङ्गलादि वार्तिके घटशब्दस्य घटीशब्दस्य च यद् ग्रहणं कृतं वर्तते तद्ग्रहणसामर्थ्यात् एतद् ज्ञायते यत् लिङ्गविशिष्टपरिभाषा अर्थात् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणे इति परिभाषा अनित्या भवति, नित्या न भवति, अर्थात् लक्ष्यानुरोधेनैव प्रवर्तते। कथं तद् ज्ञायते तत् पश्यन्तु। घटशब्दः पुल्लिङ्गे, तस्यैव स्त्रीलिङ्गे घटी इति शब्दः। तर्हि घटीशब्दः व्यर्थः खलु अत्र, एवं खलु। अचः विधानाय न हर्तेरनुद्यमने च इत्यनेन अच् खलु क्रियते। घटहरः घटीहरः इति उभयमपि रूपं साधनीयम् अच् प्रत्ययान्तं। तर्हि घट इति प्रातिपदिकेनैव घटी इति लिङ्गविशिष्टस्यापि प्रातिपदिकस्य ग्रहणं भवितुमर्हति खलु। अतः घटीग्रहणं व्यर्थमेव वार्तिककारेण कृतमस्ति खलु। इति चेत् व्यर्थं न कृतमस्ति। वार्तिककारः अत्र किमपि ज्ञापयितुम् इच्छति। किम्? यत् क्वचित् प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं न भवति। एतज्ज्ञापनाय एव सः प्रकृते घटिति प्रातिपदिकेन लिङ्गविशिष्टस्यापि घटी इति स्त्रीलिङ्गे विद्यमानस्यापि ग्रहणं न भवति। यद्यपि भवितुमर्हति, परन्तु सः केषाञ्चन प्रयोगाणां सिद्ध्यर्थं, लक्ष्यसिद्ध्यर्थं तथा अत्र ज्ञापयन्नस्ति घटीग्रहणं कृत्वा। नाम लिङ्गविशिष्टपरिभाषा अत्र न प्रवर्तते चेत् घटशब्दात् घटी इति स्त्रीलिङ्गविशिष्टशब्दस्य प्रातिपदिकस्य ग्रहणं न भवति इति अस्ति विशेषः। अतः घटघटी इत्यत्र घटी इति स्त्रीलिङ्गे विद्यमानस्य शब्दस्य ग्रहणाज्ञापकादेव लिङ्गविशिष्टपरिभाषा अनित्या भवति। कुत्रचित् प्रवर्तते, कुत्रचित् न प्रवर्तते, लक्ष्यानुरोधेनैव प्रवर्तते। लक्ष्यसिद्धिः यदि तर्हि प्रवृत्तिः, लक्ष्यसिद्धिः यदि न तर्हि न प्रवृत्तिः इति भावः। अतः प्रकृते अपि द्विषति तपः, हम्म, द्विषतीं तापयति इत्यत्रापि अ, तत्र खच् न भवति। खच् नास्ति चेत् खजाश्रितः ह्रस्वः अपि न भवति खचि ह्रस्वः इत्यनेन। अतः द्विषति तापः इत्येव तत्र प्रयोगः भवति इति भावः। समीचीनम् अवगतं वा मान्याः, अथवा कोऽपि प्रश्नः अस्ति यदि पृच्छन्तु। लक्ष्मणन् जी। अवगतम् आचार्य। धन्यवादः। इदानीम् अग्रे वयं गच्छामः। अग्रिमं सूत्रं वर्तते वाचियमौ व्रते
वाचि सप्तमी विभक्ते है एकवचनान्तं भवति वाच इति चकारान्तस्य शब्दस्य वाचि यमः पञ्चम्यन्तं भवति पञ्चमी विभक्ते है एकवचनान्त व्रते सप्तम्यन्तं भवति सप्तमी विभक्ते है एकवचनान्त तत्र आम् प्रियवशे वदः खच् इत्यतः खच् अनुवर्तते कर्मण्यण् इत्यतः कर्मणि सुपिस्थ इत्यतः सुपि इति च अनुवर्तते आम् यमः इति पञ्चम्यन्तमुक्तं खलु आम् तत्र यम उपरमे इति भवति धातुः तत्र सूत्रार्थं पश्यन्तु वाक् शब्दे उपपदे वाक् शब्दे उपपदे नाम वाच् वाक् वाचौ वाचः एवं रूपाणि भवन्ति खलु तादृशे शब्दे उपपदे यमेः नाम यम धातोः खच् स्यात् परन्तु व्रते नाम व्रते गम्यमाने इति अस्ति व्रतं नाम सङ्कल्पविशेषः निर्धारणविशेषः व्रतं तादृशव्रते गम्ये एतद् भवति इति समीचीनम् एषः सूत्रार्थः रूपाणि निर्मातव्यानि वर्तन्ते वाचञ्यमः इति इति रूपं तत्र निर्मातव्यम् अस्ति इदानीं प्रक्रियायाः आरम्भं कुर्मः आदौ अत्र च उदाहरणं प्रदत्तं वर्तते वाचञ्यमः मौनव्रती इति हम्म, तर्हि तत्र आम् विग्रहः भविष्यति वाचं यच्छति यम धातोः यच्छ इति रूपं जायते इषु गमीयमां छः इत्यनेन मकारस्य स्थाने छकारादेशं कृत्वा अतः विग्रहे यमति इति न यमति इति प्रयोगः न भवति यच्छति इति भवति यतः गम धातोः गमति इति न भवति गच्छति इति भवति तद्वत् यम धातोः यच्छति इति भवति अतः वाचि यमो व्रते नाम वाचं यच्छति इति विग्रहे तत्र वाच इति कर्मण्युपपदे यम धातोः वाचि यमो व्रते इत्यनेन खच् प्रत्ययः भवति का स्थितिः जाता वाच सुबलुक् इत्यादिकं कृत्वा वाच यम खच् खचः अवशिष्यते वाच यम इति जातं खलु इदानीम् अत्र वाच इति चकारान्तः अस्ति शब्दः चकारान्तात् तत्र वाच्यम् इति कथं लभ्येत पश्यन्तु अत्र वाच्यम् इति कथं लभ्येत उमागमः तु न सम्भवति सम्भवति चेदपि सः तु वा इत्यत्र आकारात् परतः आगत्य स्थास्यति अतः वाच इति शब्दस्य अमन् अम् अन्ते आगत्य युक्तः भवतु तदा एव खलु वाचम् इति भविष्यति तदर्थम् अत्र अमन्तत्वस्य निपातनं क्रियते तदर्थम् अग्रिमं सूत्रं पठ्यते तत् सूत्रं किम् वाचञ्यमपुरन्दरौ च इति वाचञ्यम एकः शब्दः एषः निपातितः पुरन्दरः अपरः शब्दः एषः निपातितः समीचीनम् किम् एतत् सूत्रं कथयति षष्ठाध्यायस्य तृतीयपादस्य वर्तते एतत् सूत्रम् एतत् सूत्रं कथयति आदौ पदच्छेदं पश्यन्तु वाचञ्यम पुरन्दरौ इति प्रथमाविभक्ति द्विवचनान्तमस्ति च इति अव्ययं पदम् अस्ति सम्यक् किमपि अत्र नाम अनुवृत्तिः विशेषेण नास्ति अतः सूत्रे सूत्रार्थः वर्तते पश्यन्तु वाक् पुरोः अमन्तत्वं निपात्यते नाम वाचञ्यम इत्यत्र पूर्वपदं यदस्ति वाच तस्य वा वाच्यम् इति अमन्तत्वेन निपातनं क्रियते पुरन्दर इत्यत्र यः पूर्वशब्दः पूर्वपदः पूर्वपदभूतः भवति रेफान्तः तस्य च
अमन्तत्वं पुरम् इति रूपेण निपात्यते। यद्यपि पुरन्दरशब्दस्य चर्चा तु इतोपि न आरब्धा वर्तते, वयं तु वाचञ्यमः इति प्रयोगस्य सिद्धिं कुर्वन्तः स्मः। सम्यक्। तर्हि एतेन सूत्रेण किं कृतं? वाचशब्दस्य अमन्तत्वं निपातितं। का स्थितिः जाता? वाचं यम् अ, वाचं वाचम वाचं यम, मौनुस्वारः इत्यनेन मकारस्य अनुस्वारः वाचञ्यमः। कः कस्य कृते उच्यते वाचञ्यमः? यः मौनव्रती भवति, मौनम् अवधारयति। मौनमपि एकं व्रतं भवति। आदिनं किमपि न वदिष्यामि, तूष्णीं तावत्। तद्वस्तु तस्य साधकाः तथा कुर्वन्ति। यथा अस्माकं शब्दे महती शक्तिः भवति। वयं यद् वदामः मुखात्, तत्र शरीरस्य महतः ऊर्जायाः भागः प्रयुक्तः भवति, नाम शक्तिः प्रयुक्ता भवति। यदि वयम् एकं 24 hours न वदामः, किमपि न वदामः मुखात्, तर्हि पश्यन्तु भवन्तः अग्रिमदिवसे अद्भुतां शक्तिमन्तः अनुभविष्यन्ति। सा रोगप्रतिरोधकशक्ति वा भवतु, इम्युनिटी पावर्, अथवा अस्माकं आत्मविश्वासरूपिणी शक्तिः वा भवतु, तादृशं बलं मौने भवति। अतः केचन साधकाः विशिष्टानां शक्तीनाम्, अन्तर्निहितानां शक्तीनाम्, अथवा शारीरिकस्य शरीरस्य भौतिक्याः शक्त्याः रक्षणार्थं च कदाचित् मौनव्रतं धारयन्ति, सप्ताहे वा मासे वा एकवारं। केचन तु तत्र चातुर्मास्यादिसङ्कल्पं पुरस्सरमपि प्रवर्तन्ते। अस्तु, तर्हि वाचञ्यमः इति उदाहरणम् अवगतं वा मान्यः? लक्ष्मणन् महोदय, अस्ति वा लक्ष्मणन् जी? अस्तु, कदाचित् तस्य नेट्वर्क् समस्या स्यात्, अग्रे पश्यामः। प्रत्युदाहरणमुच्यते। व्रते किम् अशक्त्यादिना वाचं यच्छति इति वाग्यामः। नाम वाचियमो व्रते इत्यत्र व्रतार्थे गम्यमाने एव खच् भविष्यति। हम्म? यदि तन्नास्ति तर्हि प्रकृते, नाम व्रतार्थः नास्ति यदि, तर्हि खच् अपि न भविष्यति, अपि च तत्र अमन्तत्वस्य निपातनम् अपि न भविष्यति इति। अतः तत्र किं रूपं भविष्यति? वाचं यच्छति इति वाग्यामः इति भविष्यति। तर्हि वाच अम् इति कर्मण्यपपदे यं धातोः कर्मण्यनित्यनेन अण् प्रत्ययः भवति, उपधा वृद्धिः भवति। यम् इत्यस्य याम् इति जायते अत उपधायाः इत्यनेन। तर्हि वाच याम वाच याम, चोकु इत्यनेन चकारस्य कुत्वं तस्य जष्ट्वं वाग् याम, वाग्यामः इति। अशक्त्यादिना वाचं यच्छति, नाम तस्य व्रतार्थः कोऽपि नास्ति, परन्तु तत्र अ, नाम मौने तस्य शक्तिः नास्ति। अत्र द्विधा अर्थः लभ्यते। मौने शक्तिः नास्ति, किमपि वक्तव्यमेव भवति, अन्यथा न प्रचलिष्यति कार्यम्। इदानीम् आपणे उपविष्टः, आपणिकः अस्मि, अहं वणिक् अस्मि, ततः मौनव्रतं धारयामि चेत् कथम्? कोऽपि मम आपणं प्रति नागमिष्यति। अतः तत्र मौने तस्य अशक्तिः अस्ति, सः मौनं कर्तुं न शक्नोति। अथवा अन्तः अशक्तिः अस्ति, अशक्त्या वा, नाम शरीरे शक्तिः नास्ति, अशक्त्या वा किमपि वदति, वदन्नस्ति, तादृशः अपि वाग्यामः भवितुम् अर्हति। तत्र अण् प्रत्ययः भवति इति भेदः।
स्पष्टं प्रत्युदाहरणम्। अस्तु तर्हि मन्ये भवतां स्पष्टं स्यात्। अद्यतनपाठे एतावदेव पर्याप्तम्। अग्रिमकक्षायाम् अग्रिमं सूत्रं पठामः। पुरन्दरशब्दविषये चर्चा भविष्यति। मङ्गलम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते राम। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य कृदन्तप्रकरणस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे एषः तत्र पञ्चचत्वारिंशः पाठः। एकक्षणं तथैव स्मरामि। पञ्चचत्वारिंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय अग्रिमं सूत्रमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः गच्छति।